హరి ఓం శ్రీమన్నారాయణీయము డెబ్బది రెండవ దశకము అక్రూరుని ఆగమనము కంసోధనారదగిరా व्रजवासिनं त्वां कंसोधनरदगिरा व्रजवासिनं त्वाम् आकर्ण्यदीर्णहृदय स हि गान्धिनेयम् आकर्ण्यदीर्णहृदयस्य हि गान्धिनेयम् आहूय कार्मुकमखत् चलतो भवन्तम् आहूय कार्मुकमखच्चलतो लभन्तं भवन्तम् आनेतु मेन महिनो दहिनाधसायिन् आनेतु मेन महिनो दहिनाधसायिन् कंसोध व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदय स हि गान्धिनेयम् आहूय कार्मुकमच्छलतो भवन्तम् महिनो अक्रूर एष भवदङ्घ्रिपरश्चिराय अक्रूर एष भवदङ्घ्रि त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वां तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार आनन्दभार ूरितरम् भार अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासं सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथ गणां गणांस्त्वयि धार्यमाणा गच्छन् मनोरथ गणां गणांस्त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवम् आस्वादयन् मुहुरपाय भयेन दैवम् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणां स्वय धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवम् सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयं द्रक्ष्यामि किं स्विदपि नाम परिष्व किं वक्ष्यते स खलु माम् क्वनु वीक्षितः स्यात् किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्थं निनायस भवन्मयमेव मार्गम् इत्थं विनायस भवन्मयमेव मार्गम् द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् किं वक्ष्यते स खलु माम् त्वानुवीक्षितः स्यात् निनायस भवन्मेयमेव मार्गम् भूयः क्रमादभिविसन् भवदङ्घ्रिपूतं पूयः क्रमादभिसन् भवदङ्घ्रिपूतं वृन्दावनं हरविरिञ्च सुराभिवन्द्यं वृन्दावनं हरवीरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवाप न पङ्कजाक्ष किं किं दशान्तरमवाप न पङ्कजाक्ष भूय क्रमादभिविसन् अवदङ्घ्रिपूतं वृन्दावनं हरभिरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवाप न पङ्कजाक्ष

भवच्चरणाङ्कितेषु त्वां भवचराणाङ्कितेषु किं भ्रूमहे बहुजनाहि तदापि जाताः किं ब्रूमहे बहुजनाहि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन् एवं तु भक्तितरला विरलाः परात्मन् पस्यन्न वन्दत भवद्विहृतिस्थलानि त्वां सुष्ववेष्टत भवच्चरणाङ्कितेषु किं भ्रूमहे बहुजना हि तदापि जाता एवं तु भक्तितरला विरलाः परात्मन् सायं स सा गोपभवनानि सायं स गोपभवनानि भवच्चरित्रगीतामृत भवच्चरित्रगीतामृत प्रसृतकर्णरसायनानि प्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव सरितेव किलोह्यमानो पस्यन् प्रमोद सरितेव किलोह्यमानो कि गच्छन् भवद् भवन गच्छन् भवद् भवन सायं स गोपभवनानि भवच्चरित्रगीतामृत कर्णरसायनानि पश्यन् प्रमोदसरितेव सरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद्दर्श पशु दोह विलोकलोलं तावद्दर्श पशुदोह विलोकलोलं गतिमिव प्रतिपालयन्तं गतिमिव प्रतिपालयन्तं भूमन् भवन्तमयमग्रजवन्तमन्तः

गात्रौ सायन्तनाप्लव विशेष द्वौ पीतनील रुचिराम्बर द्वौ पीतनील रुचिराम्बर लोभनीयौ नाति प्रपञ्च धृत भूषण चारुर्वेशौ नातिप्रपञ्च धृत भूषण चारुर्वेशौ मन्दस्मितार्द्रवदनौ स युवां ददर्श मन्दस्मिता द्रवदनौ स युवां ददर्श सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्च मन्दस्मितार्द्रवदनौ स युवां ददर्श दूराद्रथात् समवरुह्य नमंतमेनं दूराद्रथात् समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् थाप्यभक्तकुलमौळिमथोपगूहन् हर्षान्मिताक्षरगिरा कुशलानुयोगी हर्षान्मिताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोध गृहं निनेथ पाणिं प्रगृह्य सबलोध गृहं निनेध दूराद्रथात् समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमधोपगूहन् हर्षान्मिताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य समलोध गृहं निनेथ नन्देन साकममितादरमर्चयित्वा नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां वार्तां तं यादवां तदुदितां वार्तां गोपेषु भूपतिनिदेशकथां निवेद्य गोपेषु भूपतिनिदेशकथा कथां ना निवेद्य नानाकथाभिरिहतेन निशा मनैषी नानाकथाभिरिहतेन ना निशा मनैषीः नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्य वार्तां गोपेषु भूपतिनिलेशकथां निवेर्य नानाकथाभिरिहतेन निशामनैषी चन्द्रागृहे किमुत चन्द्रभगा गृहेनु चन्द्रागृहे किमुत चन्द्रभगागृहेणु राधागृहेणु भवने किमु मैत्रविन्दे राधागृहेणु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुचैः धूर्तो विलम्बित इति प्रमदाभिरुचैः आशङ्कितो निसिमरुत्पुरनाथ पायाः आशङ्कितो निशि मरुत्पुरनाथ पायाः चन्द्रागृहे किमुत चन्द्रभगागृहे नु राधागृहे नु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुचैः आशङ्कितो निशि मरुत्पुरनाथ पायाः ಅಕ್ರೂರಿನ ಆಗಮನ ಅನು ಡಬ್ಬದ ಸು ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಹರಿ ಹೋ